गणपतिम् गणपतिगुं हवामहे गणपतिमिति गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजम् ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणः ब्रह्मणस्पते पदा आनः न शृण्वन्नोतिभिः ऊतिभिः सीदा ऊतिभिरित्यूतिभिः सीदसादनम् सादनमिति सादनम् उपयन्ति यन्ति प्राजापत्यम् पशुम् प्राजापत्यमिति प्राजापत्यम् पशुमा आलभन्ते लभन्ते यज्ञः यज्ञो वै प्रजापतिः प्रजापतिर्यज्ञस्य प्रजापतिरिति प्रजापतिः अननुसर्गायाभिभक्तः अननुसर्गायेत्यननुसर्गाय अभिवर्त इतः अभिवर्त इत्यभिवर्तः इतः षण्मासः मासो ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवति ब्रह्म वै अभिवर्तः अभिवर्तो ब्रह्मणा अभिवर्त इत्यभिवर्तः ब्रह्मणैव एव तत्सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभिवर्तयन्तः अभिवर्तयन्तोयन्ति अभिवर्तयन्त इत्यभिवर्तयन्तः यन्ति प्रतिकूलमिव प्रतिकूलमिति प्रतिकूलम् इव हीतः इतः सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवहागः लोक इन्द्रक्रतुम्नः न आभरा भरपिता पिता पुत्रेभ्यो यथेति यथा शिक्षानः नो अस्मिन् पुरुहूतयामनि पुरुहूतेति पुरुहूता यामनि जीवाः ज्योतिः ज्योतिरशीमहि अशीमहीति इत्यमुतः अमुत आयतागुंषट् आयतामित्यायताम् षण्मासः मासो ब्रह्मसामम् भवति ब्रह्मसाममिति ब्रह्मसामम् भवत्ययम् अयम् वै लोकः लोको ज्योतिः प्रजा ज्योतिः प्रजेति प्राजा ज्योतिरिममेव तल्लोकम् पश्यन्तोऽभिवदन्तः अभिवदन्त इत्यभिवदन्तः आयन्ति यन्तीति यन्ति देवानाम् वै वा अन्तम् जग्मुषामिन्द्रियम् वीर्यमपाक्रामत् तत्क्रोशेन वा अपारुन्धत
अरुन्धत तत् तत्क्रोशस्य क्रोशस्य क्रोशत्वम् क्रोशत्वं यत् क्रोशत्वमिति क्रोशात्वम् यत्क्रोशेन क्रोशेन चात्वारस्यान्ते अन्ते स्तुवन्ति स्तुवन्ति यज्ञस्यैव एवान्तम् अन्तम् गत्वा श्लोकभागः आहवनीयस्यान्ते आहवनीयस्येत्याहवनीयस्य अन्ते स्तुवन्ति स्तुवन्त्यग्निम् अग्निमेव उपद्रष्टारम् कृत्वा उपद्रष्टारमित्युपद्रष्टारम् कृत्वर्ध्यम् उपयन्ति यन्ति प्रजापतेर्हृदयेन हविर्धानेऽन्तः हविर्धान इति हविः धाने अन्तस्तुवन्ति स्तुवन्ति प्रेमाणमेव अस्य गच्छन्ति श्लोकेन पुरस्तात् सदसस्तुवन्ति अनुश्लोकेन पश्चात् अनुश्लोकेनेत्यनुश्लोकेन पश्चाद्यज्ञस्यैव एवान्तम् अन्तम् गत्वा श्लोकभाजो भवन्ति श्लोकभाज इति श्लोकभाजः भवन्ति नवभिरध्वर्युः नवभिरिति नवाभिः अध्वर्युरुत् उद्गायति गायति नव वै पुरुषे प्राणा इति प्राणाः प्राणानेव प्राणानिति प्राणान् एव यजमानेषु दधाति सर्वा ऐन्द्रियो भवन्ति प्राणेष्विति प्राणेषु एवेन्द्रियम् इन्द्रियम् दधत्यप्रतिहृताभिः अप्रतिहृताभिरित्यप्रतिहृताभिः उद्गायति गायति तस्मात् पुरुषः सर्वाण्यन्यानि शीर्ष्णाङ्गानि प्रत्यजति अजति शिर एव न पञ्चदशगोरथन्तरम् पञ्चदशमिति पञ्चदशम् रथन्तरम् भवति रथन्तरमिति रथन्तरम् भवति इन्द्रियमेव अवरुन्धते सप्तदशो भवति सप्तदश इति सप्तदशः बृहदन्नाद्यस्यावरुध्यै अन्नाद्यस्येत्यन्नाद्यस्य अवरुद्ध्या इत्यवरुध्यै अधो इत्यधो प्रैव एव तेन जायन्त एकविगोषम् भद्रम् एकविगोषमित्येकविगोषम् भद्रम् विपदासु प्रतिष्ठित्यै विपदास्विति द्विपदासु प्रतिष्ठित्यै पत्नयः प्रतिष्ठित्या इति प्रतिष्ठित्यै पत्नय उपगायन्ति मिथुनत्वाय प्रजात्यै
मिथुनत्वायेति मिथुनात्वाय प्रजात्या प्रजापतिः प्रजात्या इति प्राजात्यै प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्राजाः असृजतसः सोकामयत अकामयतासाम् आसामहम् अहगो राज्यम् राज्यम् परीयाम् इयामिति इति तासाम् गो राजनेन राजनेनैव एव राज्यम् राज्यम् पर्ययेत् ऐतत् तद्राजनस्य राजनस्य राजनत्वम् राजनत्वम् यत् राजनत्वमिति राजनत्वम् यद्राजनम् राजनम् भवति भवति प्रजानामेव प्रजानामिति प्राजानाम् एव तत् तद्यजमानाः यजमाना राज्यम् राज्यम् पर्यन्ति यन्ति पञ्चविकोशम् भवति पञ्चविकोशमिति पञ्चविकोशम् भवति प्रजापतेः प्रजापतेराप्त्यै प्रजापतेरिति प्रजापतेः आप्त्यै पञ्चभिस्तिष्ठन्तः पञ्चभिरिति पञ्चभिः तिष्ठन्तस्तुवन्ति स्तुवन्ति देवलोकम् देवलोकमेव देवलोकमिति देवलोकम् अभिजयन्ति जयन्ति पञ्चभिरासीनाः पञ्चभिरिति पञ्चभिः आसीना मनुष्यलोकम् मनुष्यलोकमेव मनुष्यलोकमिति मनुष्यलोकम् अभिजयन्ति जयन्ति दशसम् सम्पद्यन्ते पद्यन्ते दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते पञ्चधा विनिषद्यः पञ्चधेति पञ्चधा विनिषद्यः स्तुवन्ति विनिषद्येति विनिषद्य स्तुवन्ति पञ्चदिशः दिशो दिक्षु दिक्ष्वेव एव प्रतिष्ठन्ति तिष्ठन्त्येकैकया स्तुतया एकैकयेत्येकया अस्तुतया समायन्ति दिग्भ्यः समायन्तीति समायन्ति दिग्भ्य एव दिग्भ्य इति दिग्भ्यः अन्नाद्यमवसम् अन्नाद्यमित्यन्नाद्यम् सम्भरन्ति ताभिरुद्गाता उद्गातेत्युद्गाता उद्गायति दिग्भ्यः दिग्भ्य एव दिग्भ्य इति दिग्भ्यः अन्नाद्यमो सम्भृत्य अन्नाद्यमित्यन्नाद्यम् सम्भृत्य तेजः सम्भृत्येति सम्भृत्य तेज आत्मन् दधते तस्मादेकः प्राणः सर्वाणि प्राण इति प्राणः सर्वाण्यङ्गान्यवति अवत्यधो अधो इत्यधो यथा सुपर्ण उत्पतिष्यन् सुपर्ण इति सुपर्णः उत्पतिष्यन् शिरः उत्पतिष्यन्नित्युत्पतिष्यन् शिर एवम् उत्तमम् कुरुते उत्तममित्युत्तमम् कुरुत एवमेव
एव तत् तद्यजमानाः यजमानाः प्रजानामुत्तमाः प्रजानामिति प्राजानाम् उत्तमा भवन्ति उत्तमेत्युत्तमाः भवन्त्यासन्दे आसन्देमुद्गाता आसन्देमित्यासन्दीम् उद्गातारोहति उद्गातेत्युद्गाता आरोहति रोहति साम्राज्यम् साम्राज्यमेव साम्राज्यमिति साम्राज्यम् एव गच्छन्ति गच्छन्ति प्लेङ्खम् प्लेङ्खगो होता होता नागस्य नागस्यैव एव पृष्ठम् पृष्ठगो रोहति रोहन्ति कूर्चौ कूर्चावद्धर्युः अद्धर्युर्ब्रह्मस्य ब्रह्मस्यैव एव विष्टवम् विष्टवम् गच्छन्ति गच्छन्त्येतावन्तः एतावन्तो वै वै देवलोकाः देवलोकास्तेषु देवलोका इति देवलोकाः तेष्वेव एव यथा पूर्वम् प्रति यथा पूर्वमिति यथा पूर्वम् प्रतिष्ठन्ति तिष्ठन्त्यथो अथो आक्रमणम् अथो इत्यथो आक्रमणमेव आक्रमणमित्याक्रमणम् एव तत् तत्सेतुम् सेतुम् यजमानाः कुर्वते सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यै अर्केण वै सहस्रशः प्रजापतिः सहस्रश इति सहस्राशः प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजता प्रजा इति प्राजाः असृजतताभ्यः ताभ्य इलान्देनेराम् इलाम् लोतामव अवारुन्ध अरुन्धयतु यदर्क्यम् भवति प्रजाः प्रजा एव प्रजा इति प्राजाः एव तद्यजमानाः यजमानाः सृजन्ते इलान्दम् भवति प्रजाभ्य एव प्रजाभ्य इति प्राजाभ्यः एव सृष्टाभ्य इराम् लोतामव अवरुन्धते तस्माद्याम् यागो समागो सत्रगो समृद्धम् क्षोधुकाः समृद्धमिति समृद्धम् क्षोधुकास्ताम् तागो समाम् प्रजा प्रजा इति प्राजाः इषगो हि ह्यासाम् ऊर्जमाददते आददत इत्याददते यागो समाम् युद्धमक्षोधुकाः युद्धमिति अर्धम् अक्षोधुकास्ताम् तागो समाम् प्रजा इति प्राजाः न हि ह्यासाम् आसामिषम् ऊर्जमाददते आददत उत्क्रोधम् आददत इत्याददते उत्क्रोधम् कुर्वते उत्क्रोधमित्युतो क्रोधम् कुर्वते यथा बन्धान् मुमुचानाः उत्क्रोधम् कुर्वते उत्क्रोधमित्युतो क्रोधम् कुर्वत एवमेव तत् तद्यजमानाः यजमाना देवबन्धान् मुमुचानाः देवबन्धादिति देवबन्धात् मुमुचाना
उत्क्रोधम् कुर्वते उत्क्रोधमित्युतो क्रोधम् कुर्वत इषम् इषमूर्जम् ऊर्जमात्मन् आत्मन् दधाना बाणः बाणः शततन्तुः शततन्तुर्भवति शततन्तुरिति शततन्तुः भवति शतायुः शतायुः पुरुषः शतायुरिति शतायुः पुरुषः शतेन्द्रियः शतेन्द्रिय आयुषि शतेन्द्रिय इति शता इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतिष्ठन्ति तिष्ठन्त्याजिम् आजिम् धावन्ति धावन्त्यनभिजितस्य अनभिजितस्याभिजित्यै अनभिजितस्येत्यनभिजितस्य अभिजित्यै दुन्दुभे अभिजित्या इत्यभिजित्यै दुन्दुभे समाघ्नन्ति समाघ्नन्ति परमा समाघ्नन्तीति समाघ्नन्ति परमा वा एषा वाक्या या दुन्दुभौ दुन्दुभौ परमामेव एव वाचमव अवरुन्धते रुन्धते भूमिदुन्दुभिमा भूमिदुन्दुभिमिति भूमिदुन्दुभिम् आघ्नन्ति घन्ति या यैव एवेमाम् इमाम् वाक् प्रविष्टा प्रविष्टेति प्राविष्टा तामेव एवा अवरुन्धते रुन्धतेऽथो अथो इमाम् अथो इत्यथो इमामेव एव जयन्ते सर्वा वाचः वाचो भवन्ति सर्वासाम् वाचामवरुध्या आर्द्रे अवरुध्या इत्यवरुध्ये आर्द्रे शर्मन् व्यायच्छेते इन्द्रियस्य यायच्छेते इति आयच्छेते इन्द्रियस्यावरुध्ये अवरुध्या इत्यवरुध्ये अन्यः क्रोशति प्राण्यः अन्यः शगुंसति य आक्रोशति पुनाति आक्रोशतीत्याक्रोशति पुनात्येव एनान् सः स यः प्रशगोंसति भूतेषु प्रशगोंसतीति प्राशगोंसति भूतेष्वेव अन्नाद्यम् दधाति अन्नाद्यमित्यन्नाद्यम् ददात्युषिकृतम् अशिकृतम् च अशिकृतमित्युषिकृतम् च वै वा एते देवकृतम् च देवकृतमिति देवाकृतम् च पूर्वैर्मासैरव अवरुन्धते भूतेच्छदा गोसामानि भूतेच्छदामिति भूतेच्छदा सामानि भवन्त्युभयस्यावरुध्यै अवरुध्ययन्ति अवरुध्या इत्यवरुध्यै यन्ति वै वा एते मिथुनाद्ये ये संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्तीत्युपायन्ति अन्तर्वेदि मिथुनौ अन्तर्वेदीत्यन्तः वेदि मिथुनौ सम्भवतः भवतस्तेन तेनैव एव मिथुनान्न नयन्ति यन्ति चर्मावा भिन्दन्ति पाप्मानमेव एषामव भिन्दन्ति मापा अपरात्सीर्मा माति अतिव्यात्सीः
यात्सीरिति इत्याह आह सम्प्रति सम्प्रत्येव सम्प्रतीति सम्प्रति एवैषा येषाम् पाप्मानम् अवभिन्दन्ति भिन्नञ्जुलकुम्भान् उदकुम्भानधिनिधाय उदकुम्भानित्युदा कुम्भान् अधिनिधाय दास्यः अधिनिधायेत्यभिनिधाय दास्यो मार्जालीयम् परिनृत्यन्ति नृत्यन्ति पदः पदो निघ्नतिरिदम् मधुम् इदम् मधुम् गायन्त्यः इदम् मधुमिदेदम् मधुम् गायन्त्यो मधु वै देवानाम् परममन्नाद्यम् परमम् अन्नाद्यमित्यन्ना अद्यम् परममेव एवान्नाद्यम् अन्नाद्यमित्यन्ना अद्यम् रुन्धते पदः पदो निघ्नन्ति महीयामेव एवैषु एषु दधतीति दधति विचक्रम इति व्यक्रमता यस्मात् पशवः पप्रेव भ्रगोषेरन् स एतेन यजेत तदाप्नोत् तरप्तोर्यामस्याप्तोर्यामत्वम् एतेन वै देवाजयित्वा जित्वा यङ्कामकामयन्त तमाप्नुवन् यङ्कामम् कामयते तमेतेन प्रोदि श्रियः कान्ताय कल्याणनिधयेऽर्थिराम् श्रीवेङ्कटनिवासाय श्री